ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र क्षन्तव्यः भवादिप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य मङ्गलम् अपि मया क्रियते पुनः। श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। अस्य प्रकरणस्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः अनुदात्तं इत आत्मनेपदम् इति। अस्मिन् सूत्रे तत्र सूत्रार्थकरणसमये धातोः इति किम् इति यदुक्तं तद्विषये अस्माभिः चर्चा कृता। तत्र मूले एव उक्तं धातोः क्षन्तव्यः व्याख्यायाम् उक्तं धातोः किम् अदुद्रुवत्। तत्र उक्तम् अत्र अणिश्री इति चङन्तात् नात्मनेपदं नाम अणिश्री दुसृभ्यः कर्तरि चङ् इति चङन्तात् अत्र आत्मनेपदं न भवति। अतः यत् कुतः यत् चङन्तं यद् वर्तते तस्य चङन्तस्य तु तत्र धातुत्वं नास्ति, चङन्तस्य धातुत्वं नास्ति इति कृत्वा तत्र तस्मात् आत्मनेपदसंज्ञकः यः प्रत्ययः भवति तस्य उत्पत्तिरपि भवितुं नार्हति इति तत्र उक्तं। ततश्च तत्र तदन्तविधिः यः प्रयुक्तः वर्तते तदन्ताच्च धातोः नाम उपदेशे यः ङित् तदन्ताच्च धातोः इत्येवं रीत्या तदन्तविधिः यः उक्तः वर्तते तस्यापि फलं तत्र व्याख्यात्रा उक्तं। तत्र उक्तं इदंशे तदन्तविध्यभावे तु वो भूयते इत्यादौ सनाद्यन्ताधातवः इति धातुसंज्ञकात् ञङन्तात् आत्मनेपदं न स्यात् इति तत्र अस्माभिः दृष्टम्। ततश्च तत्र एतत् सूत्रगतः विचारः कृतः। ततः स्वरितञ्ञितः कर्तृभिप्राये क्रियाफले इति च तत्र सूत्रम् अस्माभिः पठितं। स्वरितञ्ञितः इत्यादि सूत्रस्य तत्र अर्थः अस्माभिः दृष्टः। स्वरितेतः ञितश्च धातोः आत्मनेपदं स्यात् कर्तृगामिनि क्रियाफले इति। नाम तत्र स्वरितेत यः धातुः भवति अपि च ञित् यः धातुः भवति तादृशात् धातोः आत्मनेपदसंज्ञकः प्रत्ययः भवति यदि क्रियायाः फलं यद् वर्तते तत् कर्तृगामित्वं भजते तर्हि। तत्र होता याज्यया यजति, वेतनेन यज्ञदत्तभृतः देवदत्तः पचति इत्यादिषु यजति पचति इत्यादिषु तत्र क्रियायाः फलं परगामी भवति इति कृत्वा आत्मनेपदत्वं न भवति। यदि तु आत्मगामी एव क्रियायाः फलम् अत्रापि भवेत् तर्हि तु नूनमेव अत्र आत्मनेपदसंज्ञकः प्रत्ययः एव भवति इति तत्र अस्माभिः व्याख्यायां दृष्टम्। अस्माकं क्रमे तु नाम ग्रन्थक्रमानुसारं तु यानि उदाहरणानि तत्र भविष्यन्ति तानि तु तत्र अग्रे अनुपदमेव वक्ष्यन्ते। ततः परं तत्र अस्माभिः अग्रे सूत्रं पठितं। नाम आत्मनेपदसंज्ञकाः प्रत्ययाः तु एभ्यः धातुभ्यः भवन्ति इति स्पष्टता प्राप्ता, परन्तु अधुना परस्मैपदसंज्ञकाः ये प्रत्ययाः वर्तन्ते ते केभ्यः धातुभ्यः भवेयुः इति चेत् तदर्थं तत्र उक्तं यत्
सूत्रमेव अस्माभिः पठितं शेषात् कर्तरि परस्मैपदम् इति। तत्र नाम तस्य अर्थः दृष्टः, नाम शेषः नाम कः भवति। गतसूत्रद्वयेन यदुक्तं वस्तुतः सः शेषः भवति इति तत्र अस्माभिः पठितं। तत्र अतएव तत्र सूत्रार्थः कृतः। कः नाम तत्र आत्मने पदनिमित्तहीनात् धातोः तादृशः यः धातुः यः नाम यस्मिन् आत्मनेपदप्रत्ययस्य आत्मनेपदसंज्ञकस्य प्रत्ययस्य उत्पत्त्यर्थं यत्किमपि निमित्तं न भवति तानि च निमित्तानि गतसूत्रद्वयेन उक्तानि। अनुदात्तेत्वं स्यात्, ङित्त्वं स्यात्, स्वरितेत्वं स्यात् अथवा ङित्त्वं स्यात्। अतः इमानि निमित्तानि यत्र न दृश्यमानानि वर्तन्ते तत्र धातोः नाम तादृशधातोः यस्य आत्मनेपदनिमित्तत्वं नास्ति तत्र तादृशात् धातोः कर्तरि परस्मैपदं भवति इति तत्र अस्माभिः दृष्टम्। अस्मिन्नेव सन्दर्भे तत्र इदमपि उक्तं व्याख्यात्रा अनेन भूधातोः कर्तरि लस्य परस्मैपदं सिद्धं। नाम एतेन विधानेन तत्र भूधातुः यः भवति यश्च भूधातुः तत्र धातुपाठे प्रथमः एव धातुः श्रूयते। अतः तस्मात् प्रकृते कर्तृर्थे लस्य परस्मैपदं सिद्धं, नाम लस्य स्थाने परस्मैपदसंज्ञकः प्रत्ययः भवति इति अस्माभिः तत्र पठितम्। तदनन्तरं तत्र नाम आत्मनेपदप्रत्ययाः केभ्यः धातुभ्यः भविष्यन्ति, परस्मैपदसंज्ञकाः च प्रत्ययाः केभ्यः धातुभ्यः भविष्यन्ति इत्येतस्मिन् विषये उक्त्वा ग्रन्थकारेण यद् अग्रिमं सूत्रमारब्धं तत् अग्रिमं सूत्रम् अपि अस्माभिः तत्र पठितुं तत्र नाम तस्य आरम्भः कृतः। तच्च अग्रिमं सूत्रं तत्र तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः इति अस्माभिः लक्षितम्। अतः तत्र अस्मिन् सूत्रे अस्य सूत्रस्य गते पाठे अस्माभिः केवलः तत्र पदविभागः एव दृष्टः। अत्र कानि कानि पदानि वर्तन्ते तेषां पदानां च विभक्तिनिर्देशः एव केवलः अस्माभिः गते पाठे तत्र कृतः आसीत्। अस्य सूत्रस्य विषये अस्माभिः इतोपि यः विशेषः भवति अथवा अत्र ये विशेषाः उक्ताः वर्तन्ते ते अधुना पठनीयाः वर्तन्ते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे भुवादिप्रकरणस्य पञ्चमः पाठः प्रवृत्तः। अधुना तावत् भुवादिप्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः अग्रे आरब्धो भवति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र तिवादिनवके युगवत्पर्यायेण एकदवित्रादिकतिपयरूपेण वा प्राप्ते युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः अस्मद्युत्तमः शेषे प्रथमः इति व्यवस्थां वक्ष्यन् प्रथमादिसंज्ञां तावदाह तिङस्त्रीणि त्रीणि इति। तत्र समस्तपदमपि सूत्रे वर्तते। अस्माभिः सूत्रस्य पदपरिचयः तु गतपाठे प्राप्तः एव। प्रथममध्यमोत्तमाः इति समस्तपदं भवति। तत्र प्रथमश्च मध्यमश्च उत्तमश्च इत्येवं रीत्या विग्रहः क्रियते। इतरेतरयोगद्वन्द्वः समासः च अस्मिन् पदे भवति। सम्यक् ततः अग्रे कथयति। तत्र तिङः षट्त्रिकाः सूत्रार्थस्य बोधनादपि पूर्वम् अथवा सूत्रार्थे प्रवेशादपि पूर्वं
तत्र अपेक्षितान् कांश्चन अंशान् उपस्थापयति। किं कथयति? तिङः षट् त्रिकाः एवं खलु। प्रथमः तत्र त्रिकः कः? तिप्तस्थि एवं खलु। नाम त्रयाणां समुदायविशेषः त्रिकः इत्युच्यते। द्वितीयः त्रिकः कः? सिप्तस्थ। तृतीयः त्रिकः कः? मिप् वस् मस्। चतुर्थः त्रिकः कः? त आतां झ। पञ्चमः त्रिकः कः? थास् आथां ध्वम्। षष्ठः त्रिकः कः? इट् वहि महिम् इत्येवं रीत्या षट् त्रिकाः तिङः वर्तन्ते। तिङ् च कः भवति इत्यपि वयं जानीमः। कथयति? संज्ञास्तु तिस्रः एवं खलु। परन्तु संज्ञास्तु तिस्रः एव वर्तन्ते। काः? याः सूत्रे अत्र उच्यमानाः वर्तन्ते ताः काः? प्रथम इति संज्ञा, मध्यम इति संज्ञा, उत्तम इति च संज्ञा, तास्तु तिस्रः वर्तन्ते। कथयति? इति यथासङ्ख्यसम्भवात् एकैकस्य त्रिकस्य तिसृषु संज्ञासु प्राप्तौ आहा इति। नाम षट् त्रिकाः वर्तन्ते, संज्ञास्तु तिस्रः। संज्ञाः प्रथम मध्यम उत्तमाः इत्येवं रीत्या तिस्रः संज्ञाः वर्तते। कथयति? इति यथासङ्ख्यसम्भवात्। नाम यथासङ्ख्यनियमः तत्र प्रवर्तेत इति कृत्वा इति यथासङ्ख्यासम्भवात्। ओहो, यथासङ्ख्य असम्भवात् इति वक्तव्यं। यथासङ्ख्यसम्भवात् इति नास्ति, यथासङ्ख्य असम्भवात् तदेव। यथासङ्ख्यमनुदेशस्समानाम् इति नियमः अत्र प्रवृत्तिं नार्हति खलु। कुतः नार्हति? यतोहि तत्र त्रिकाः तु वर्तन्ते षट्, संज्ञाः तिस्रः एव वर्तन्ते। यदि तु संज्ञाः अपि षडेव भवन्ति स्म तदा यथासङ्ख्यनियमः वक्तुं शक्यते स्म, परन्तु तथा नास्ति। मानवः त्रिकाः षट् वर्तन्ते, संज्ञाः तु तिस्रः एव वर्तन्ते। अतः तदेव कथयति यथासङ्ख्य असम्भवात्। नाम यथासङ्ख्यनियमः अत्र न प्रवर्तते। एकैकस्य त्रिकस्य तिसृषु संज्ञासु प्राप्तौ, तिसृषु संज्ञासु प्राप्तासु आह इति। नाम सर्वः अपि त्रिकः यः वर्तते, यथा सु औ क्षन्तव्यः तिप् तस् झि, एतस्य प्रथमसंज्ञा अपि मध्यमसंज्ञा अपि उत्तमसंज्ञा अपि प्राप्येत एवं खलु। इमाः संज्ञाः पुरुषाणां भवति। प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः एवं खलु। पुरुष इति नाम, एतेषां पुरुष इति नाम तत्तु प्राचीनानां संज्ञा भवति। प्राचीनैः तद् यथा उक्तं तद् पाणिनिना अथवा अस्माभिरपि तथैव तत् स्वीक्रियते, तदग्रे वक्ष्यते एवं खलु। कथयति? नाम एकैकस्य त्रिकस्य तिसृषु संज्ञासु प्राप्तासु आह। नाम तर्हि एकैकस्यापि त्रिकस्य तिस्रः अपि संज्ञाः प्राप्ताः, परन्तु तथा नापेक्षितम्। एकैकस्य त्रिकस्य तिस्रः संज्ञाः अत्र नापेक्षिताः वर्तन्ते, अनिष्टता भविष्यति एवं खलु। किमाह? तिङः उभयोः पदयोः इति सूत्रार्थः द्रष्टव्यः। मूले यः कृतः वर्तते तस्य नाम मूले उक्तं सूत्रार्थम् अपि वयं द्रक्ष्यामः। ततः पूर्वमत्र किं किम् अनुवर्त्यमानं वर्तते तदपि अत्र पश्यामः। नाम किं किम् अत्र अनुवर्तते सम्यक्। कथयति अग्रे? लफ् परस्मैपदम् इत्यतः परस्मैपदम् इति नाम तस्य आवृत्तिः भवति, क्षन्तव्यम् अनुवृत्तिः भवति। कथयति? तङानाम् आत्मनेपदम् इत्यतः आत्मनेपदम् इति नाम तस्मात् सूत्रात् आत्मनेपदम् इति अनुवर्तते। आत्मनेपदम् इति च अनुवृत्तं षष्ठ्या विपरिणम्यते। नाम तस्य षष्ठीविभक्तिद्वारा विपरिणामः भवति, अथवा षष्ठीरूपेण विपरिणामो भवति इति भावः।
एवं खलु कथयति। ततश्च परस्मैपद आत्मनेपदयोः उभयोः अपि प्रत्येकं त्रयः त्रिकाः सन्ति इति यथासङ्ख्यं प्रथमादिसंज्ञाः प्रवर्तन्ते इति भावः। एवं खलु, एवं किल। नाम परस्मैपदमिति स्वीकृतम्, आत्मनेपदमिति अपि स्वीकृतं। तेन स्वीकरेण किं तस्य नाम तयोः द्वयोः पदयोः स्वीकारेण किं तदेव उक्तं खलु, तद् उभयमपि अनुवृत्तं षष्ठ्यन्ततया विपरिणम्यते। अतः कथयति ततश्च परस्मैपद आत्मनेपद उभयोरपि प्रत्येकं त्रयः त्रिकाः सन्ति इति यथासङ्ख्यं प्रथमादिसंज्ञाः प्रवर्तन्ते इति भावः। नाम गतसूत्रेभ्यः यदा अत्र आत्मनेपदम् इत्यस्यापि अनुवर्तनं भवति, परस्मैपदम् इत्यस्यापि अनुवर्तनं भवति, तदा तदनुवृत्तिवशादेव परस्मैपदपक्षे त्रयः त्रिकाः वर्तन्ते, आत्मनेपदपक्षे च त्रयः त्रिकाः वर्तन्ते इति अर्थः स्पष्टतया ज्ञातः भवति। तथा चेत् यथासङ्ख्यनियमः अधुना अत्र प्रवृत्तिम् अर्हति। तदेव कथयति प्रत्येकं त्रयस्त्रिकाः सन्ति इति यथासङ्ख्यं प्रथमादिसंज्ञाः प्रवर्तन्ते इति भावः। एवं खलु अग्रे कथयति प्रथमादिषु पुरुषसंज्ञा तु प्राचीनाचार्यशास्त्रसिद्धा इति बोध्यम्। एवं किल। अस्तु, इतः पूर्वं तर्हि प्राक्तनपङ्क्तिः या वर्तते तत्र इतोपि किञ्चित् अस्माभिः चिन्तनीयं नाम स्पष्टतार्थं वक्तव्यम्। इदानीं यथासङ्ख्यनियमः प्रवर्तते परस्मैपद आत्मनेपदविभागेन, एवं किल। तत्र तर्हि तिप्तस्झि एतेषां प्रथमसंज्ञा, सिप्तस्थ एतेषां मध्यमसंज्ञा, मिप् वस् मस् एतेषाम् उत्तमसंज्ञा। एवं आत्मनेपदपक्षे अपि त्रयः त्रिकाः आयातः, त आतां झ एतेषां प्रथमसंज्ञा, त आतां थास् आथां ध्वम् एतेषां मध्यमसंज्ञा, इट् वहि महिङ् एतेषां च उत्तमसंज्ञा भवति। एवं खलु। अतः एवं रीत्या अत्र क्रमेण तर्हि यथासङ्ख्यनियमः प्रवर्तते। यदा आत्मनेपदत्वेन परस्मैपदत्वेन तत्र विभागः सम्पन्नः भवति तदा। सम्यक्। अग्रे कथयति प्रथमादिषु पुरुषसंज्ञा तु प्राचीनाचार्यशास्त्रसिद्धा इति बोध्यं। नाम अस्माभिरपि पुरुष इति व्यवहारः क्रियते खलु। प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इत्यादिरूपेण अस्माभिरपि व्यवहारः क्रियते एव किल। अतः तत्र या पुरुषसंज्ञा वर्तते सा पुरुषसंज्ञा तु प्राचीनाचार्यशास्त्रसिद्धा, नाम प्राचीनैः स्वस्वशास्त्रे सा संज्ञा व्यवहृता वर्तते। अतः वयमपि तां संज्ञाम् अत्र तेषाम् आदरानुरोधेन, नाम तेषु अस्माकम् आदरः भवति इति कृत्वा तेषाम् अत्र पुरुषत्वेन व्यवहारः क्रियते। सः प्रसिद्धः व्यवहारः कश्चन वर्तते। अतः प्रथमपुरुषः अथवा प्रथमपुरुषसंज्ञा, मध्यमपुरुषसंज्ञा, उत्तमपुरुषसंज्ञा इत्येवं रीत्या अस्माभिः तत्र व्यवहारः कर्तुं शक्यः। एवं खलु। अग्रे कथयति अथ प्रथमादिपुरुषेषु एकैकस्मिन् पुरुषे। एवं खलु। प्रथमः पुरुषः, मध्यमपुरुषः, द्वितीयः पुरुषः। सूत्रार्थस्य अस्मिन् सूत्रार्थे यः विषयः वक्तव्यः आसीत् सः सम्पन्नः। एतदेव खलु बोधयति सूत्रार्थं। मूले पश्यन्तु, तिङः उभयोः पदयोः, उभयोः नाम आत्मने तत्र परस्मैपदं यद् वर्तते, आत्मनेपदं च यद् वर्तते। परस्मैपदं नाम प्रथमे नवप्रत्ययाः, आत्मनेपदं नाम ततः अग्रे विद्यमानाः ये नवप्रत्ययाः। एवं खलु। अतः तदेव तिङः उभयोः पदयोः त्रयः त्रिकाः क्रमात् एतत् संज्ञाः स्युः।
नाम तत्र त्रयः त्रिकाः ये वर्तन्ते तिप्तस्थि सिप्तस्थ मिप् वस्मस् इति त्रयः परस्मैपदपक्षे त आताञ्झ थास् आधां ध्वम् इडवहि महिङ् इति च आत्मनेपदपक्षे एतत् संज्ञाः स्युः। किं संज्ञाः स्युः इति चेत् प्रथमपुरुषसंज्ञाः मध्यमपुरुषसंज्ञाः उत्तमपुरुषसंज्ञाः च क्रमशः भवेयुः इति भावः। तर्हि आहत्य तदेव ये प्रथमः त्रिकः यः वर्तते तस्य प्रथमपुरुषसंज्ञा उभयत्रापि, मध्यमः त्रिकः यः वर्तते तस्य मध्यमपुरुषसंज्ञा उभयत्रापि, तृतीयः च त्रिकः यः वर्तते तस्य उत्तमपुरुषसंज्ञा उभयत्रापि। एवं प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इत्येवं रीत्या तत्र एतेषां त्रिकाणाम् इमाः संज्ञाः तत्र ज्ञेयाः। समीचीनं। ततः अग्रे इदानीम् अग्रिम नाम अथ इत्यतः वयं व्याख्यायां द्रष्टुं शक्नुमः। अथ इत्यस्मात् अग्रिमसूत्रस्य अधुना तत्र नाम आवश्यकता अथवा पठनं कर्तव्यमस्ति तस्य विषये कथयितुम् अथवा तत्सम्बन्धिनीम् अवतरणिकाम् उपस्थापयन् वर्तते व्याख्याता। कथयति अथ प्रथमादिपुरुषेषु एकैकस्मिन् पुरुषे प्रत्ययत्रिकात्मके नाम एकैकोऽपि पुरुषः प्रत्ययत्रिकात्मकः वर्तते खलु। नाम तत्र त्रयः प्रत्ययाः भवन्ति। प्रथमः पुरुषः नाम तिप्तस्थि अथवा त आताञ्झ, मध्यमपुरुषः नाम सिप्तस्थ अथवा थास् आथान्ध्वम्, उत्तमः पुरुषः नाम मिप् वस्मस् अथवा इट् वहि महिङ् इत्येवं रीत्या अत्र भवन्ति त्रयः पुरुषाः। एवं खलु। तदेव अग्रे कथयति अथ प्रथमादिपुरुषेषु एकैकस्मिन् पुरुषे प्रत्ययत्रिकात्मके युगपत्पर्यायेण वा एकैकप्रत्यये प्राप्ते नाम भूधातोः तत्र प्रथमपुरुषस्य विवक्षा अस्ति इति यदि कथयामः तर्हि तत्र प्रथमपुरुषे त्रयः वर्तन्ते खलु प्रत्ययाः नाम प्रथमत्रिके। तर्हि भूधातोः प्रथमपुरुषस्य विवक्षायां कदाचित् एकः प्रत्ययः अपि भवेत्, कदाचित् द्वौ प्रत्ययौ अपि भवेतां, कदाचित् बहवः प्रत्ययाः अपि भवेयुः, त्रयः अपि कदाचित् भवेयुः युगपत्। एवं खलु। तदेव कथनेऽस्ति प्रथमादिपुरुषेषु, आदि इत्यनेन मध्यमः अपि ग्राह्यः उत्तमः अपि ग्राह्यः पुरुषः। एकैकस्मिन् पुरुषे प्रत्ययत्रिकात्मके प्रत्ययत्रिकात्मकः यः एकैकोऽपि पुरुषः वर्तते तस्मिन् युगपत्पर्यायेण वा प्राप्तं नाम युगपत् नाम सर्वोऽपि त्रयः अपि प्रत्ययाः तत्र विद्यमानाः स्युः, ते एकस्मिन्नेव क्षणे कस्माचित् धातोः उत्पन्नाः स्युः अथवा पर्यायेण अथवा क्रमशः अपि कदाचित् प्राप्तिः स्यात्। पर्यायेण वा एकैकप्रत्यये प्राप्ते नाम तत्र एकैकः यः प्रत्ययः वर्तते सः तत्र प्राप्तः भवति इति। पर्यायेण एकः एकः वा अथवा युगपद् वा सर्वेपि प्रत्ययाः तत्र प्राप्ताः भवेयुः। एवं खलु। कथयति प्राप्ते द्व्येकयोर्द्विवचनैकवचने बहुषु बहुवचनम् इति व्यवस्थार्थम् एकवचनादिसंज्ञाम् आह इति। नाम द्व्येकयोर्द्विवचनैकवचने यत्र द्वौ अपेक्षितौ तत्र द्विवचनं भवति, यत्र एकः एव विवक्षितः तत्र एकवचनमेव भवति, यत्र बहवः विवक्षिताः तत्र बहुवचनं च भवति इति एषः विषयः अस्माभिः तत्र पूर्वं पठितः वर्तते। क्व शब्दाधिकारे सम्यक्। अतः प्रकृते अपि एतेषु कस्य एकवचनसंज्ञा वर्तते, कस्य द्विवचनसंज्ञा वर्तते, कस्य च तत्र बहुवचनसंज्ञा वर्तते इत्येतस्मिन् विषये तत्र अधुना उच्यमानं वर्तते। यतोहि एतेषु
कः एकवचनसंज्ञां भजते अथवा के एकवचनसंज्ञकाः भवन्ति, के द्विवचनसंज्ञकाः भवन्ति, के च बहुवचनसंज्ञकाः भवन्ति इति एषः विषयः तत्र यदा स्फुटः भवति तदा तत्तद्विवक्षायां यथा एकत्वस्य विवक्षा वर्तते, द्वित्वस्य विवक्षा वर्तते अथवा बहूनां विवक्षा वर्तते, तर्हि तादृशविवक्षायां तत्र त्रयाणां नाम तत्र सः संज्ञकः प्रत्ययः एव तत्र उपस्थितः भवति। यदा इदं स्फुटतया ज्ञातं भवति यद् एषु त्रिकेषु कः प्रत्ययः एकवचनसंज्ञकः अथवा के प्रत्ययाः द्विवचनसंज्ञकाः अथवा के प्रत्ययाः अथवा कः प्रत्ययो वा तत्र बहुवचनसंज्ञकः भवति इति। तदर्थं प्रकृते सूत्रम् अग्रे आरभ्यते। तच्च सूत्रम् अस्माभिः इदानीम् अग्रे पठ्यते। सूत्रं वर्तते तान्येकवचन द्विवचन बहुवचनान्येकशः इति। तत्र सूत्रे पदविभागः द्रष्टव्यः वर्तते। तत्र सूत्रे प्रथमं पदं भवति तानि। इमानि पदानि नाम तानि इति यत् पदं वर्तते तत् प्रथमाविभक्तेः एकवचनान्तं वर्तते। तत्ते तानि नपुंसकलिङ्गे सम्यक् तद्विषये च अस्माभिः पूर्वं विस्तरेण पठितमेव। तानि एकवचन द्विवचन बहुवचनानि इति द्वितीयं पदं भवति। इदं पदमपि प्रथमा विभक्तौ एव भवति, नाम प्रथमाविभक्तेः बहुवचनान्तम् इदं पदं भवति। ततः एकशः इति एतत्तु अव्ययपदं भवति, शस् प्रत्ययान्तम्। अस्मिंश्च विषये अस्माभिः तद्धितेषु विस्तरेण पठितं वर्तते। एकशः इति शस् प्रत्ययान्तम् अव्ययं भवति। समीचीनं। तर्हि प्रकृते समस्तपदमेकं वर्तते। किम्? एकवचन द्विवचन बहुवचनानि। तस्य विग्रहः कथम्? एवं चेत् एकवचनञ्च द्विवचनञ्च बहुवचनञ्च एकवचन द्विवचन बहुवचनानि। एवं रीत्या तत्र इतरेतरयोगद्वन्द्वसमासः भवति। प्रकृते तिङस्त्रीणि प्रथममध्यमोत्तमाः इत्येतस्मात् तिङः त्रीणि इत्यनयोः द्वयोः पदयोः अनुवर्तनं भवति इति। आम्, तर्हि इदानीम् अग्रे किं कथयति सूत्रकारः व्याख्याता तदपि द्रष्टव्यम्। इतः पूर्वं तान्येक एवम् उक्त्वा इङ्गितं कृतवान् खलु। ततः प्राक्तनपङ्क्तयश्च अस्माभिः अत्र पठिताः एव। कथयति तच्छब्देन पूर्वसूत्रोपात्तानि प्रथममध्यमोत्तमाख्यानि तिङः त्रीणि परामृश्यन्ते इति। एवं खलु। नाम तानि नाम इत्यत्र यः तच्छब्दः वर्तते तेन किं ज्ञायते, तानि नाम कानि इति तदेव उच्यते। नाम तच्छब्दः यः तानि इत्यत्र प्रयुक्तः वर्तते। पुनः पश्यन्तु व्याख्यायाः पङ्क्तिं। तच्छब्देन पूर्वसूत्रोपात्तानि मध्यम उत्तमव्याख्यानानि। क्षन्तव्यं प्रथममध्यमोत्तमाख्यानि तिङस्त्रीणि नाम यानि पूर्वस्मिन् सूत्रे तत्र उपात्तानि नाम गृहीतानि वर्तन्ते। तिङः त्रीणि परामृश्यन्ते नाम तेषां त्रयः त्रिकाः ये विभक्ताः प्रथममध्यम उत्तमादिनामभिः ते परामृश्यन्ते। केन परामृश्यन्ते? तानि इति शब्देन परामृश्यन्ते इति भावः। एवं खलु। कथयति तदाह लब्ध प्रथमादिसंज्ञानीति। मूले पश्यामः।
लब्धप्रथमादिसंज्ञानि तिङः त्रीणि त्रीणि वचनानि प्रत्येकम् एकवचनादिसंज्ञानि स्युः इति सूत्रार्थः। एवं खलु कथयति एकशः इत्यस्य विवरणं प्रत्येकम् इति। एकशः इत्यस्य विवरणं प्रत्येकम् कथयति संख्यैकवचनाच्च वीप्सायाम् इति शसिति भावः। क्व एकशः इत्यत्र अस्मिंश्च विषये अस्माभिः तत्र तद्धितेषु श्रुतम्। एवं खलु इति शसिति भावः नाम एतेन सूत्रेण प्रकृते तत्र नैव नाम एकशः इत्यत्र एतेन सूत्रेण केन सूत्रेण यत् तद्धितेषु अस्माभिः संख्यैकवचनाच्च वीप्सायाम् इत्यनेन सूत्रेण शस् प्रत्ययः भवति। शसन्तानां च अव्ययत्वं भवति इति तत्रैव अस्माभिः पठितं। बहुशः अल्पशः इत्यादीनि अन्यत्रापि शस् प्रत्ययान्तानि रूपाणि अस्माभिः दृष्टानि एव। समीचीनं। ततः अग्रे अत्र भिन्नः नाम अग्रिमं सूत्रम् अत्र वक्ष्यते। परन्तु एतावता किं ज्ञातं नाम सूत्रार्थः यः तत्र कृतः वर्तते कः लब्धप्रथमादिसंज्ञानि तिङस्त्रीणि त्रीणि वचनानि प्रत्येकं तत्र प्रत्येकम् एकवचनादिसंज्ञानि स्युः। नाम तर्हि पश्यन्तु यावन्तः अपि तत्र त्रिकाः वर्तन्ते तेषां त्रीणि त्रीणि वचनानि यानि वर्तन्ते अतः प्रथमः त्रिक् तस्य प्रथमं वचनम् अथवा तस्य प्रथमानि वचनानि यानि सन्ति तानि कानि इति सु औजस्। एवमेव सर्वत्र इमानि एव सन्ति प्रथमः द्वितीयः तृतीयः इत्येवं रीत्या। एवं खलु अतः तदेव उक्तं त्रीणि त्रीणि वचनानि प्रत्येकम् एकवचनादिसंज्ञानि स्युः। नाम प्रत्येकं नाम सु इत्यस्य तिप् इत्यस्य एकवचनसंज्ञा तस् इत्यस्य द्विवचनसंज्ञा झि इत्यस्य च बहुवचनसंज्ञा इत्येवं रीत्या तत्र संज्ञाविभागः भवतु इति अभिप्रायः। एकवचन द्विवचन बहुवचनादिसंज्ञाः तत्र भवेयुरेव इति तत्र उच्यते। सम्यक् इति तत्र एतावान् विशेषः अस्मिन् सूत्रे आसीत्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवम् युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इत्यस्ति अग्रे तत्र सूत्रम्। तत्र सूत्रे युष्मदि इति प्रथमं पदं वर्तते। इदं तावत् सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र युष्मद् इति शब्दः यः वर्तते प्रकृतिभूतः तस्य अनुकरणं विधाय इदं प्रयुक्तं वर्तते युष्मदि। यद्यपि युष्मद् इति शब्दस्य सप्तमीविभक्तौ तु त्वयि इति रूपं भवति एकवचने। परन्तु शब्दमात्रनिर्देशार्थम् एवं प्रकृतेः अनुकरणं विधाय सूत्रकारः तत्र प्रयुङ्क्ते विभक्तिः तच्च वयं जानीमः। नायं नूतनः विषयः अस्माकं कृते असकृत् एतादृशी व्यवस्था सूत्रेषु दृष्टा वर्तते। अग्रे कथयति उपोच्चारितं पदम् उपपदम्। उपोच्चारितं नाम समीपोच्चारितं नाम समीपे उच्चारितं यत् पदं भवति तद् उपपदम् इति भवति। एवं किल अग्रे उच्यते युष्मदि समीपोच्चारिते सति इत्यर्थः। नाम युष्मत् शब्दः यः वर्तते तस्मिन् समीपे एव उच्चारिते सति नाम समीपे एव यदा तस्य उच्चारणं क्रियते
सम्यक्। ततः नाम कस्य समीपे क्रियते तद् यथा त्वं पठसि, पठसि इति क्रियापदं वर्तते, तत्र उपपदं त्वम् इति भवति, नाम समीपे एव उच्चारितं वर्तते, पठति इति क्रियापदस्य। सम्यक्। अग्रे कथयति समानाधिकरणे, नाम तत्र उपपदे इत्यपि सप्तम्यन्तं वर्तते, समानाधिकरणे इत्यपि सप्तम्यन्तं वर्तते, स्थानिनि इत्यपि सप्तम्यन्तं पदं वर्तते, अपि इति अव्ययं भवति, मध्यमः इति प्रथमान्तं पदं भवति। आहत्य युष्मदि उपपदे समानाधिकरणे स्थानिनि अपि मध्यमः, षट् पदानि इमानि षट्पदात्मकम् इदं सूत्रं भवति। षट् पदानि अत्र सूत्रे भवन्ति। एवं खलु। ततः विग्रहं कथयन् अस्ति स्वयं व्याख्याता, कथयति समानम् एकम् अधिकरणं वाच्यं यस्य इति विग्रहः। समानाधिकरणे इत्यस्य विग्रहः उच्यमानः वर्तते। एवं खलु। तर्हि प्रकृते उपपदे नाम युष्मदि उपपदे, उपपदमित्यस्य अर्थः तु उक्तः, विग्रहस्य अपि अर्थचिन्तनं कर्तव्यं वर्तते। उपपदं च अत्र शास्त्रीयम् उपपदं न ग्राह्यं। शास्त्रीयम् उपपदं नाम तत्रोपपदं सप्तमीस्थम् इति यदस्माभिः पूर्वं पठितं किल, तन्नात्र वर्तते इति अवधानं कर्तव्यम्। यच्च अस्माभिः समासेषु पठितं। प्रकृते उपपदं नाम समीपोच्चारितं, तत्रापि युष्मदि उपपदे नाम युष्मदि समीपोच्चारिते सति इति भावः। समानम् अधिकरणं वाच्यं यस्य इति विग्रहः उच्यते। एवं खलु। अधिकरणं नाम अत्र किम् आधारोऽधिकरणम् इति वा इति चेत् न, तन्न। प्रकृते अधिकरणं नाम तत्र अभिधेयः इति भवति। वाच्यं तदेव अत्रापि कथयन् अस्ति। समानम् एकम् अधिकरणं, समानम् अर्थात् एकम्, अधिकरणम् अर्थात् वाच्यं यस्य तस्मिन् समानाधिकरणे। तत् किं युष्मत् शब्दः, तर्हि तस्य केन सह समानाधिकरण्यं वर्तते इति जिज्ञासा जायते खलु। तदेव कथयति सामानाधिकरण्यञ्च युष्मदः नाम युष्मत् शब्दः यः वर्तते तस्य सामानाधिकरण्यं तिङः स्थानीभूतलकारेण विवक्षितम्। तिङः स्थानीभूतः यः लकारः वर्तते, लस्य स्थाने एव खलु तिङादेशः भवति। तेन लकारेण विवक्षितं वर्तते। किं सामानाधिकरण्यम्। एवं खलु। नाम यथा त्वं पचसि इत्यत्र पचसि इत्यत्र लकारः वर्तते, लकारस्यैव तिङादेशः जातः वर्तते सिप् रूपेण, मध्यमपुरुषस्य एकवचनविवक्षाया। एवं खलु। तस्य वाच्यं युष्मच्छब्दस्य च वाच्यं कश्चन एकः एव वर्तते, देवदत्तादिः। त्वं देवदत्तः पचसि अथवा त्वं पचसि, तर्हि लकारः यः वर्तते पचसि इत्यत्र, युष्मच्छब्दश्च यः वर्तते, तयोः वाच्यम् एकमेव वर्तते। एवं खलु। देवदत्तादिः यः कोऽपि, अतः सः अर्थः अत्र ग्राह्यः। सामानाधिकरण्यं युष्मदः तिङः स्थानीभूतलकारेण विवक्षितं भवति इति। एवं खलु। अग्रे कथयति लफ् परस्मैपदम् इत्यतस्तदनुवृत्तेः। तत्र
लः परस्मैपदम् इत्यतः लः इत्यस्य अनुवर्तनं भवति। अतः एतादृशः अर्थः तत्र कल्प्यते। अग्रे उच्यते तथा च फलितमाह नाम सूत्रार्थं कथयति। तिङ्वाच्यकारकवाचिनि युष्मदीति मूले पश्यन्तु। तिङ्वाच्यकारकवाचिनि युष्मदि नाम तिङः वाच्यं यद्भवति कारकं तत्कारकवाची यः युष्मद् शब्दः भवति। एवं खलु। तस्मिन् प्रयुज्यमाने अपि मध्यमः स्यात्। नाम वाक्ये तस्य युष्मच्छब्दस्य प्रयोगः क्रियते चेदपि मध्यमपुरुषः भवति, तस्य युष्मच्छब्दस्य प्रयोगः न क्रियते चेदपि मध्यमपुरुषः भवितुमर्हति इति भावः। एतत् सरलतया अत्र उदाहरणमुखेन कथयामि चेत् त्वं पचसि इत्यनेन यः बोधः जायते सः बोधः युष्मच्छब्दप्रयोगं विनापि भवति। पचसि इति कथयामि, त्वं पचसि इति कथयामि इति उभयथापि प्रयोगः भवति। बोधः जायते सत्यं, परन्तु प्रयोगसाधुत्वं यदा वयं चिन्तयेम तदा अयं पक्षः तत्र उत्तिष्ठति अथवा तत्र जिज्ञासा उत्तिष्ठति। किं पचसि एतावत् कथयामि चेदपि प्रयोगः साधुः वा, अथवा त्वं पचसि इति एव वक्तव्यं, युष्मच्छब्दस्य प्रयोगः एव तत्र कर्तव्यः इति चेत् तत्र अयं नियमः। युष्मदि उपपदे प्रयुज्यमाने अप्रयुज्यमाने वा, अर्थात् युष्मदि इति शब्दे प्रयुज्यमाने अप्रयुज्यमाने वा धातोः मध्यमपुरुषः भवितुमर्हति, भवत्येव इति भावः। एतावान् विषयः अत्र वर्तते। अयमेव विशेषेण अस्माभिः व्याख्यायां पठनीयः वर्तते, सूत्रमाध्यमेन च ज्ञातव्यः इतोपि सूक्ष्मतया वर्तते। यद्यपि नाम युष्मदि प्रयुज्यमाने अप्रयुज्यमाने अपि मध्यमपुरुषः भवति इति स्पष्टं चेत् स्पष्टम्, अत्रत्यः विषयः जातः तावदेव। तथापि कथं सूत्रस्य एवम् अर्थः निर्गतः तत्सर्वम् अस्माभिः इतोपि श्रोतव्यं वर्तते। एवं खलु। अत्र इतोपि स्पष्टतायै तत्त्वबोधिनी एकवारं द्रष्टव्या। तत्त्वबोधिन्याम् इतोपि एकैकस्य शब्दस्य अर्थः यद्यपि बालमनोरमा कृता अपि उक्तमेव, परन्तु तत्रापि एकवारं पश्यामः। पश्यन्तु किं कथयति। युष्मदि कथयति समानाधिकरणे इत्यस्य व्याख्यानं तिङ्वाच्यकारकवाचिनि इति भवति। मूले पश्यन्तु। तिङ्वाच्यकारकवाचिनि इति अर्थः कुतः लब्धः, अर्थात् समानाधिकरणे एतस्मात् लब्धः। तस्य च कथं विग्रहः कृतः। समानम् अर्थात् एकम्, अधिकरणम् अर्थात् वाच्यं यस्य, तस्य च अर्थः अस्माभिः उदाहरणमुखेनापि ज्ञातः इति कथयति तत्त्वबोधिनिकारः। भिन्नप्रवृत्तिनिमित्तानां शब्दानाम् एकस्मिन् अर्थे वृत्तिः। नाम आदौ समानाधिकरण्यं नाम किं तद् बोधयन्नस्ति। यद्यपि सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः तन्न सन्महत् परमोत्तमोत्कृष्टाः तत्र समानाधिकरणेन इति आगच्छति खलु। को आगच्छति। परमोत्तमोत्कृष्टाः पूज्यमानैः तत्र न। कथं तत् सूत्रम् यत्र समानाधिकरणेन इति आयाति सर्वान्ते कारकेषु। तस्य सूत्रस्य आरम्भः भवति पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन। तत्रापि पठितमासीत्। नाम किं नाम समानाधिकरण्यम् इति। तत्त्वबोधिनिकारः अतीव सरलतया कथयन्नस्ति। यद्यपि एषा व्याख्या प्रौढा व्याख्या भवति, परन्तु क्वचित् केचन विषयाः प्रौढत्वेपि सरलायन्ते। पश्यन्तु किं कथयति। भिन्नप्रवृत्तिनिमित्तानां नाम येषां भिन्नप्रवृत्तिनिमित्तकत्वं भवति। ते भिन्नप्रवृत्तिनिमित्ताः न भिन्नप्रवृत्त्यर्थं
अथवा भिन्नप्रवृत्त्यै निमित्तभूताः भवन्ति ये शब्दाः तेषां भिन्नप्रवृत्तिनिमित्तानां कथं विग्रहः कर्तव्यः भिन्नप्रवृत्तिनिमित्तानाम् इत्येतस्य भिन्ना प्रवृत्तिः अथवा भिन्नायै प्रवृत्त्यै निमित्तभूताः भवन्ति ये अथवा भिन्ना प्रवृत्तिः निमित्तं येषां सत्यम् एवं विग्रहः कर्तव्यः भिन्ना प्रवृत्तिः निमित्तं येषां ते भिन्नप्रवृत्तिनिमित्ताः के शब्दाः कथयति भिन्नप्रवृत्तिनिमित्तानां शब्दानाम् एकस्मिन् अर्थे वृत्तिः नाम वर्तनम् एकस्मिन् अर्थे तयोः उपस्थितिः अथवा स्थितिः सामानाधिकरण्यं स्थानिनि इत्यस्य व्याख्यानम् अप्रयुज्यमाने इति नाम सामानाधिकरणम् इति उक्तं तदनन्तरं कथयति स्थानिनि इत्यस्य व्याख्यानं भवति अप्रयुज्यमाने इति मूले पश्यन्तु तद् बालमनोरमायामपि पठनीयमस्ति स्थानिनि इत्यस्मात् अप्रयुज्यमाने इति अर्थः कुतः लभ्यते तद् युक्त्या साध्यते अर्थः समानाधिकरणे किम् इति कथयति त्वां पश्यति त्वया क्रियते तुभ्यं ददाति इत्यत्र त्वं पचति इति वत् समानाधिकरण्यं नास्ति त्वां पश्यति दर्शनक्रियायाः कर्ता कश्चन अन्यः त्वं तु कर्म अत्र समानाधिकरण्यं नास्ति लकारस्य युष्मच्छब्दस्य च त्वया क्रियते इत्यत्रापि समानाधिकरण्यं नास्ति लकारस्य युष्मच्छब्दस्य च तुभ्यं ददाति अत्रापि समानाधिकरण्यं नास्ति लकारस्य युष्मच्छब्दस्य च अतः प्रकृते तु युष्मच्छब्देन भाव्यमेव तस्य अप्रयोगः कर्तुं न शक्यते एतेषु स्थलेषु अस्तु अयं व्याख्यान्तरविषयः गतः तथापि किञ्चित् तत्र व्याख्यानम् अत्रत्यं द्रष्टुं सरलतायै स्यात् इति कृत्वा किञ्चित् तत्र भवतां ध्यानाकर्षणं कर्तुं यत्तवान् गच्छामः स्वकीयां व्याख्यां प्रति गच्छामः कथयति फलितमाह नाम सूत्रार्थः ज्ञापितः तिङ्वाच्यकारकवाचने युष्मति इति कथयति स्थानम् अर्थात् प्रसङ्गः स्थानञ्च प्रसङ्गः इति तत्र दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति प्रसङ्गशब्दः नाम स्थानशब्दस्य प्रसङ्गार्थः प्रसङ्गश्च नाम कः इति षष्ठीस्थाने योगः इति सूत्रपठनवेलायाम् अस्माभिः तत्र संज्ञाप्रकरणे एव संज्ञानं परिभाषाप्रकरणं खलु आं परिभाषाप्रकरणे एव तत्र विस्तरेण अस्माभिः स्पष्टता प्राप्ता समीचीनं कथयति स्थानं प्रसङ्गः अस्य अस्ति इति स्थानी सम्यक् तस्मिन् प्रसक्ते सति इत्यर्थः एवं खलु नाम स्थानिनि प्रसक्ते सति कथयति प्रसङ्गश्च तदर्थावगतौ सत्यां नाम प्रसङ्गः यः वर्तते सः प्रसङ्गः स्थानिनः अर्थावगतौ नाम तस्य अर्थस्य अवगमने सति एव अथवा अर्थावगतौ सत्यां वक्त्रा अप्रयोगः एव भवति नाम प्रसङ्गः नाम कः तस्य अर्थस्य अवगमनं भवति तदर्थावगतौ सत्यां वक्त्रा अप्रयोगः एव प्रसङ्गः भवति तत्र प्रसङ्गशब्दस्य अयम् अर्थः तत्र उच्यते एवं खलु दर्भाणां स्थाने शरैः प्रस्तरितव्यं दर्भः भवन्ति वा तत्र न खलु दर्भः न भवन्ति शराणामेव तत्र स्थितिः क्रियते अतः तत्र प्रसङ्गः अस्ति इत्युच्यते एवं खलु एवं किल अतः प्रसङ्गः नाम तदेव नाम अप्रयोगः इति भावः कथयति तथा च स्थानिनि इत्यनेन नाम सूत्रे स्थानिनि इति यत् प्रयुक्तं तेन उपपदभूते युष्मदि उपपदभूतः यः युष्मद् वर्तते प्रयोगं विना स्वार्थं बोधयति सति इत्यर्थः
नाम तस्य प्रयोगः न क्रियमाणः वर्तते, तथापि स्वस्य बोधं कारयत् वर्तते, तत् उपपदम् इति अर्थः। कस्मादागच्छति? स्थानिनि इत्यस्मादागच्छति। स्वार्थं बोधयति सति इत्यर्थः पर्यवस्यति इति, नाम अयमर्थः तत्र लब्धो भवति। तदाह अप्रयुज्यमान इति, नाम स्थानिनि इत्यस्माद् अयमर्थः आगतः। कः? युष्मदि अप्रयुज्यमाने, नाम अप्रयुज्यमाने इति अर्थः स्थानिनि इत्यस्माद् आगतः इति भावः। एवं किल? अतः प्रकृते तत्र अयम् अर्थः युक्त्या अस्माभिः, नाम या युक्तिः अत्र प्रदत्ता वर्तते तया युक्त्या ज्ञातव्यः अयम् अर्थः। तदाह अप्रयुज्यमाने इति तदुक्तमेव। अग्रे कथति स्थानिनि इत्यनुक्तौ, यदि स्थानिनि इति नोच्येत तर्हि किं स्यात्? तदस्ति अग्रे इदानीम् अत्र चर्च्यमानम्। स्थानिनि इत्यनुक्तौ, नाम स्थानिनि इति यदि न कथ्येत तर्हि युष्मदि उपपदे प्रयुज्यमाने एव मध्यमः स्यात्। एवं खलु? यतो हि स्थानिनि इत्यस्य अर्थः कः? अप्रयुज्यमाने इति अर्थः वर्तते। तद् यदि नास्ति तर्हि युष्मदि प्रयुज्यमाने, युष्मदि उपपदे प्रयुज्यमाने, नाम तस्य प्रयोगः यदा भविष्यति तदा एव मध्यमः स्यात् इति अर्थः भविष्यति। तेन किं कथयति? ततश्च राम पाहि इत्यादौ अव्याप्तिः स्यात्। हे राम पाहि, अस्मिन् शब्दे तु युष्मत् शब्दः न प्रयुक्तः, तथापि मध्यमपुरुषस्य प्रयोगः तत्र दृश्यते। पाहि, पारक्षणे इति धातोः लोटि मध्यमपुरुषस्य एकवचने प्रयोगः भवति पाहि। तत्र अव्याप्तिः स्यात्। कस्य? मध्यमपुरुषस्य। मध्यमपुरुषः नाम तत्र सिप् प्रत्ययः, तस्य स्थाने हि इति भवति। अतः स्थानिनि नाम अप्रयुज्यमाने अपि युष्मद्युपपदे इति अर्थस्वीकारार्थं स्थानिनि इति सूत्रे पठितं वर्तते इति भावः। एवं खलु? अग्रे कथयति अपि न लब्धमाः, नाम सूत्रे अपि इति शब्दः यः प्रयुक्तः तेन कः अर्थः लभ्यते? कथयति प्रयुज्यमाने अपि। एवं किल? नाम यदा प्रयुज्यते युष्मत् शब्दः तदापि, तदेव कथयति युष्मद्युपपदे आम्, नाम अपि न अयम् अर्थः लभ्यते, नाम यदा तस्य प्रयोगः क्रियते तदा अपि मध्यमपुरुषः स्यात्। तस्य प्रयोगः न क्रियते, नाम अप्रयुज्यमाने युष्मदि, तदा अपि भवत्येव मध्यमपुरुषः। एवं खलु? अग्रे कथयति युष्मद्युपपदे स्थानिनि इत्येवोक्तौ, नाम अपि ग्रहणं यदि न क्रियेत सूत्रे युष्मद्युपपदे समानाधिकरणे स्थानिनि मध्यमः इत्येव उच्येत, यदि अपि ग्रहणं यदि न क्रियेत तर्हि अपि ग्रहणसामर्थ्यात् प्रयुज्यमाने अपि इति अर्थः यः लब्धः, सः अर्थः यदि न स्यात् तर्हि कथयति नाम युष्मद्युपपदे स्थानिनि इत्येव उक्तौ राम त्वं पाहि इत्यादौ, हे राम त्वं पाहि इत्यादौ युष्मत् प्रयोगे मध्यमो न स्यात् इति। नाम युष्मत् शब्दप्रयोगे मध्यमपुरुषः तत्र न स्यात् इति भावः। यतोहि स्थानिनि अपि न यः अर्थः लब्धः वर्तते, कः? प्रयुज्यमाने अपि, एतस्य अर्थस्य प्राप्तिः न स्यात्। कदा? यदि अपि इति ग्रहणं न क्रियेत तर्हि यत्र युष्मत् शब्दः प्रयुक्तः वर्तते तत्र मध्यमपुरुषः न स्यात्। एवं खलु? अत्र अतीव जागरूकतया सूक्ष्मया बुद्ध्या अवगन्तव्या वर्तते पङ्क्तिः एषा। अतः राम त्वं पाहि अत्र प्रयुक्तः युष्मत् शब्दः,
प्रयुज्यमानेऽपि इति अर्थः लभ्यते अपि शब्दकारणात्, सूत्रे यत् अपि शब्दः प्रयुक्तः, तर्हि अपि एव नास्ति, तर्हि प्रयुज्यमाने अपि उपपदे इति अर्थः न लप्स्यते। प्रयुज्यमाने अपि उपपदे इति चेत् तर्हि राम त्वं पाहि इत्यत्र युष्मच्छब्दप्रयोगः यः त्वम् इत्यनेन रूपेण कृतः वर्तते, तस्मिन् प्रयुक्ते सति मध्यमपुरुषः न स्यात्, अपेक्षितं रूपं यदस्ति तन्न लभ्येत। अतः रामपाहि इत्यत्र इत्यादौ अपि मध्यमपुरुषः स्यात्, हे राम त्वं पाहि इत्यादावपि मध्यमपुरुषः स्यात् इति एतदर्थं तत्र अपि ग्रहणं क्रियते इति भावः। एवं किल? अग्रे तदेव अग्रे कथयन्नस्ति, अतोऽपि ग्रहणम् इति भावः, अतोऽपि ग्रहणम्, अथ अपि इत्यस्य ग्रहणम् एतदर्थं कृतं वर्तते इति। एवं किल? अग्रे कथयति, अत्वं त्वं सम्पद्यते इत्यत्र तु न मध्यमपुरुषः, अन्यः कश्चन विचारः उपस्थाप्यते, प्रयोगः अस्ति, अत्वं त्वं सम्पद्यते। एवं खलु? तर्हि अत्वं त्वं सम्पद्यते, सम्पद्यते इति प्रथमपुरुषः कुतः? वा न वा? अत्वं त्वं सम्पद्यसे इति कुतः नोच्यते? तदेव कथयति, नाम इत्यादिषु तु सम्पद्यते इति प्रथमपुरुषः एव, मध्यमपुरुषः नास्ति। इत्यत्र तु न मध्यमपुरुषः, कुतः कथयति, तत्र युष्मच्छब्दस्य गौणत्वात्। एवं खलु? प्रकृते युष्मच्छब्दः गौणः वर्तते, प्राधान्यं नास्ति युष्मच्छब्दस्य। प्राधान्ये सत्येव युष्मच्छब्दप्रयोगः, गौणे सति न। यतः अत्र प्राधान्यं कस्य वर्तते? प्राधान्यं वर्तते अभूततद्भावस्य। इदञ्च अयञ्च अभूततद्भावः अस्माभिः कृभ्वस्ति योगे सम्पद्य कर्तृच्युः इत्यत्र कृत्सु पठितः, भवन्तः स्मरेयुः। तत्र अभूततद्भावस्य प्राधान्यं वर्तते, न तु युष्मच्छब्दस्य प्राधान्यं वर्तते। अतः तत्र मध्यमपुरुषः भवति इति नास्ति। अत्वं त्वं सम्पद्यसे इति न भवति, अत्वं त्वं सम्पद्यते इत्येव उच्यते इति काचित् स्पष्टता अस्मिन् विचारे अत्र कृता। अग्रे कथयति, भवान् आगच्छति इत्यादौ केचन इत्थं शङ्कां कुर्वन्ति, किं भवान् आगच्छति, भवान् अपि मध्यमवदेव अन्यः पुरुषः इति भाति खलु, तत्र तर्हि प्रथमपुरुषप्रयोगः कथम्? तत्र उच्यते, भवान् आगच्छति इत्यादौ भवच्छब्दयोगे तु न मध्यमपुरुषः, भवच्छब्दयोगे मध्यमपुरुषो न भवति। कुतः? युष्मच्छब्दस्य सम्बोध्यैकविषयत्वात्। तत्र कारणं दीयते, एतस्य कारणस्य अवगन्तुं यत्नं कुर्मः। युष्मच्छब्दः यः वर्तते तस्य तु सम्बोध्यैकविषयत्वं भवति। भवच्छब्दस्य तु स्वभावेन सम्बोध्य असम्बोध्य सम्बोध्य साधारणत्वात् इत्यलम्। एवं खलु? नाम सम्बोध्यार्थः अथवा युष्मच्छब्दः सम्बोध्यः भवति। एकप्रकारेण सम्बोध्यत्वम् अस्य शब्दस्य गम्यते। कञ्चन सम्बोधयन्त इव वयम् अस्य शब्दस्य प्रयोगं कुर्मः। भवच्छब्दस्य तु तथा नास्ति। भवच्छब्दस्य तु स्वाभावेन सम्बोध्यत्वमपि भवति, असम्बोध्यत्वमपि भवति। तत्र नाम सम्बोध्य साधारणत्वं भवच्छब्दस्य भवति। एवं खलु?
इति अत्र कारणम् उक्तं वर्तते। अतः तत् साधारणत्वात् तत्र प्रथमपुरुषः एव प्रयुज्यते। युष्मच्छब्दस्य तु सम्बोध्यत्वमेव भवति इति कृत्वा तत्र मध्यमपुरुषस्य एव प्रयोगः भवति। भवच्छब्दात् तु मध्यमशब्दस्य प्रयोगः न भवति इति तत्र उच्यते। यद्यपि अस्मिन् विषये विस्तरेण उदग्रन्थेषु विशेषणवाक्यपदीयग्रन्थे अपि चर्चा कृता वर्तते इति स्मरामि। शेखरादिषु तु इतोपि अत्र नाम युष्मच्छब्दस्य सम्बोध्यैकविषयत्वं कथं भवति इत्यस्मिन् विषये अन्यापि चर्चा कृता स्यात्, भाष्यादिषु अपि स्यात्, तत्सर्वं द्रष्टव्यं। समीचीनम्। अत्र यावच्छक्ति यथामति समन्वयनाय यत्तम्, अर्थकरणाय यत्तं, तत्र अस्माभिः इतोपि चिन्तनं कर्तव्यं, नूनं स्यादेव। भवतु। एतावान् विशेषः प्रकृते भवति। इदानीम् उत्तमपुरुषस्य विषये अस्माभिः पठनीयं वर्तते। एतावता मध्यमपुरुषः कस्याम् अवस्थायां क्व भविष्यति, कस्मिन् अर्थे भविष्यति, कस्मिन् अर्थे भवति इति तु स्पष्टमेव वर्तते, परन्तु तस्य स्थानं किं वस्तुतः तत्र नियमः कश्चन उक्तः। युष्मदि उपपदे प्रयुज्यमाने अप्रयुज्यमाने वा, नाम युष्मदा सह सम्बन्धः भवति अस्य मध्यमपुरुषस्य। समीचीनम्। अतः तत्र एतावान् विषयः अत्र पठितः वर्तते। अग्रे इदानीम् उत्तमपुरुषस्य विषये पठनीयमस्ति इत्युक्तं किल। अतः तस्मिन् विषये वयं तत्र अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः क्षन्तव्यः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्या पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भ्वादिप्रकरणस्यास्य अस्माकं क्रमे षष्ठः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।